इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य गांधीनगरे 5,500 कोटिरूप्यकाणाम् अनेकासां विकासपरियोजनानाम् उद्घाटनम् आधारशिलास्थापनं च विहितवान्। रक्षामन्त्रिणा राजनाथसिंहेन उन्नत मध्यमयोद्धविमान AMCA इत्येतं कार्यक्रमं निष्पादनाय स्वीकृतिः प्रदत्ता। प्रत्यक्षकर केन्द्रीय मण्डलेन CBDT इत्यनेन आयकर प्रत्यावर्तनाय पञ्जीकरणस्य अन्तिमा तिथिः अस्मिन् वर्षे 31 जुलाईतः 15 सितम्बर पर्यन्तं विस्तारिता। बैडमिण्टन क्रीडायां शीर्ष भारतीय क्रीडिका PV सिन्धु HS प्रणय च सिंगापुर ओपन एकल स्पर्धाया द्वितीये चक्रे प्रविष्टवन्तौ। अपि च भारतस्य गुलवीर सिंहेन दक्षिण कोरियायाः गुमीनगरे एशियाई एथलेटिक्स चैम्पियनशिप इत्येतस्यां स्पर्धायां स्वर्णपदकम् अधिगतः। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् सद्यस्तनीयैः घटनाक्रमैः सिद्धं भवति यत् पाकिस्तानस्य भारतं विरुद्धं तथा कथित छद्मयुद्धम् एकं सुनियोजितं युद्धरणनीतिः वर्तते। गुजरातस्य गांधीनगरस्य महात्मा मन्दिरे एकां जनसभां सम्बोधयन् सः प्रोक्तवान् यत् मई मासस्य 6 दिनाङ्कस्य घटनानां पश्चात् भारतम् आतंकी गतिविधीनां प्रमाणयितुम् आवश्यकता नास्ति। श्रीमोदी प्रोक्तवान् यत् भारतं कश्चिदपि अशान्तिं नैव वाञ्छति। आज तक जिसे हमें प्रॉक्सी वॉर कहते थे, 6 मई के बाद जो दृश्य देखे गए, उसके बाद हम इसे प्रॉक्सी वॉर कहने की गलती नहीं कर सकते हैं। और इसका कारण है, जब आतंकवाद के 9 ठिकाने तय करके 22 मिनट में साथियों उनको ध्वस्त कर दिया। और इस बार तो सब कैमरा के सामने की सारी व्यवस्था रखी थी ताकि हमारे घर में कोई सबूत न मांगे। सः प्रोक्तवान् यत् देशः एवं प्रकारेण प्रगतिकर्तुम् आकाङ्क्षते यत् विश्वस्य कल्याणे योगदानं प्रदत्यात्। प्रशासनं कोटिशः भारतीयानाम् उत्थानाय पूर्णमनसा कार्यं कुर्वन् अस्ति। विगतमिथ्यानीतीनाम् उल्लेखं कुर्वता प्रधानमन्त्रिणा युवभ्यः आग्रहः कृतः यत् ते एतादृशानाम् ऐतिहासिकनिर्णयानाम् अध्ययनं कुर्वन्तु येन राष्ट्रियहितानां क्षरणं जातम्। प्रधानमन्त्री नरेन्द्र मोदी स्वाधीनतायाः शतवर्षाणां पूर्त्यवसरे विकसित भारतस्य दृष्टिकोणं सम्प्राप्तुं सर्वविधप्रयासाः क्रियते। अमुं स्वप्नं साकारयितुं प्रत्येकं नागरिकं निजभूमिकां निभालयिष्यति। हम गांव गांव व्यापारियों को शपथ दिलवाएं, व्यापारियों का कितना ही मुनाफा क्यों न हो, आप विदेशी माल नहीं बेचोगे। लेकिन दुर्भाग्य देखिए, गणेश जी भी विदेश से आ जाते हैं। छोटी आंख वाले गणेश जी आएंगे, गणेश जी की आंख भी नहीं खुल रही है। आपको पता ही नहीं होता है, आप हेयर पिन भी विदेशी उपयोग कर लेते हैं, कंगा भी विदेशी होता है, हमें मालूम तक नहीं है, पता ही नहीं है। दोस्तों, देश को अगर बचाना है, देश को बनाना है, तो ऑपरेशन सिंदूर ये सिर्फ सैनिकों के जिम्मे नहीं है। ऑपरेशन सिंदूर 140 करोड़ नागरिकों के जिम्मे। प्रधानमन्त्री देशवासिभ्यः भारतीयोत्पादकानाम् उपयोगं कर्तुं प्रेरितवान्। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी गांधीनगरस्य महात्मा मन्दिरे 37,500 कोटिरूप्यकाणां विकासपरियोजनानाम् उद्घाटनं विहितवान्। एतासु परियोजनासु नागरीयविकासः, आधारभूतसंरचना, जलसंसाधन प्रबन्धनं, स्वास्थ्यसेवाः, राजस्वसेवाः समेत्य नैकानि महत्वपूर्णानि क्षेत्राणि सम्मिलितानि सन्ति। रक्षामन्त्रिणा राजनाथसिंहेन उन्नत मध्यम योद्धविमान AMCA इत्येतं कार्यक्रमं निष्पादनाय स्वीकृतिः प्रदत्ता। अस्य प्रतिरूपस्य उद्देश्यं भारतस्य स्वदेशीय रक्षा क्षमतानां संवर्धनाय एकस्य सुदृढ गृह एरोस्पेस औद्योगिक पारिस्थितिकी तन्त्रस्य विकासः अस्ति। रक्षामन्त्रालयेन उक्तं यत् एतत् उन्नत मध्यम योद्धविमानादर्शः विकसितकरणाय स्वदेशीय दक्षता क्षमता इत्येतयोः उपयोगस्य दिशि एकः महत्वपूर्णः पदक्षेपः अस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
प्रत्यक्षकरस्य केन्द्रीयमण्डलेन सीबीडीटी इत्यनेन आयकर प्रत्यावर्तनाय पञ्जीकरणस्य अन्तिमा तिथिः अस्मिन् वर्षे 31 जुलाईतः 15 सितम्बर पर्यन्तं विस्तारिता अस्ति। सीबीडीटी इत्यनेन स्वस्य वक्तव्ये उक्तं यत् आईटीआर रूपेषु महत्वपूर्ण पुनरीक्षणे प्रणाल्याः विकासावश्यकतायाः टीडीएस ऋण प्रतिबिम्बे च एषः विस्तारः जनानां कृते अधिकं समयं प्रदास्यति। राष्ट्रपति द्रौपदी मुर्मू अद्य राष्ट्रपति भवने द्वितीय नागरिकालंकरण समारोहे पद्मपुरस्काराः प्रददाति। पद्मपुरस्कारः देशस्य सर्वोच्च नागरिकपुरस्कारेषु अन्यतमः अस्ति, यस्मिन् पद्मविभूषणं, पद्मभूषणं, पद्मश्री च त्रयः वर्गाः सन्ति। अस्मिन् वर्षे सर्वकारेण 49,100 यावत् पद्मपुरस्काराः घोषिताः सन्ति, येषु 7 पद्मविभूषणं, 29 पद्मभूषणं, 13,100 यावत् पद्मश्री पुरस्काराः च सन्ति। अद्य प्रायः 68 प्रख्याताः जनाः पद्मपुरस्कारेण सम्मानिताः भविष्यन्ति। तेषु भारतस्य पूर्व मुख्य न्यायाधीशः जगदीश सिंह खेहरा, कुमुदिनी रजनीकान्त लखिया च पद्मविभूषणेन पुरस्कृतो भविष्यतः। भारतेन सर्वदलीय प्रतिनिधिमण्डलैः विभिन्नदेशानां यात्रां कृत्वा आतंकवादविरुद्धं शून्य सहिष्णुतायाः नवदिल्ल्याः सन्देशः प्रसारितः। अतः वैश्विकस्तरे पाकिस्तानस्य आतंकवादस्य समर्थनं निरन्तरं प्रदर्शयति। भाजपेति दलस्य सांसदः रविशंकर प्रसादस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलम् अद्य फ्रांस देशस्य राष्ट्रिय राजधान्यां फ्रांस देशस्य वार्ताहरैः सह मिलितवान्। उपवेशनानन्तरं श्रीप्रसादः अवदत् यत् आतंकवादस्य विषये भारतस्य दृष्टिकोणम् अतीव स्पष्टं वर्तते। सः अवदत् यत् भारतेन अन्तिमविकल्परूपेण सटीक प्रहारः कृतः। सः अपि अवदत् यत् भारतेन आतंकवादी शिविरेषु तेषां वायुसेना प्रतिष्ठानेषु च आक्रमणं कृत्वा अतीव निर्णायकरूपेण प्रतिक्रिया प्रदत्ता। श्रीप्रसादः अवदत् यत् सिन्दूराभियानं सम्प्रति स्थगितम् अस्ति। And our narrative is very clear. On the issue of terrorism, the whole world needs to speak in one voice. So many designated terrorists are there in Pakistan, which UN has declared, their groups have declared, and India did a precision strike as a last resort. Sindoor is only paused. Pakistan will have to give a good account of itself, whereby they must stop terrorism, cross-border terrorism, because the entire military establishment blesses the terrorists in Pakistan. डीएमके सांसदः कनिमोझी करुणानिधेः नेतृत्वे अन्यः प्रतिनिधिमण्डलः राष्ट्रियसभायां स्लोवेनिया देशस्य राष्ट्रियपरिषदः अध्यक्षं मार्क लोट्रिक इत्यनेन सह मिलितवान्। कांग्रेस दलस्य सांसदः शशि थरूर इत्यस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलं दक्षिणामेरिकादेशस्य गुयाना देशस्य यात्रां कृतवान्। वार्ताहरान् सम्बोधयन् डॉ थरूर अवदत् यत् गुयानादेशेन भारतस्य आतंकवादीनाम् आक्रमणैः स्वस्य रक्षणस्य प्रभावीरूपेण प्रतिक्रियायाः च कार्याचरणस्य समर्थनं कृतम्। Guyana is a member of the Security Council, and as such, its voice is heard when the 15 members of the Council are formulating a response to any incident involving international peace and security. So, for example, the press statement by the Security Council condemning the terrorist attack in Pahalgam, Guyana's was one of the voices reflected in the language and strong support given to India in that press statement. तत्रैव जेडीयू सांसदः संजय कुमार झा इत्यस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलेन सिंगापुरस्य वरिष्ठ विदेशकार्याणां गृहराज्यमन्त्रिणा च सह उपवेशनं कृतम्। बैडमिण्टन क्रीडायां शीर्षभारतीय क्रीडिका पीवी सिन्धु एचएस प्रणय च सिंगापुर ओपन एकलस्पर्धायाः द्वितीयचक्रे प्रविष्टवन्तौ। महिला एकलस्पर्धायाम् अद्य सिंगापुरे सिन्धु इत्यनया क्रीडायाः प्रथमे चक्रे कनाडादेशस्य वेन यू झांग इत्यमुं 21-14, 21-9 इत्यङ्कन्तरालेन पराजितम्। भारतस्य गुलवीर सिंहेन दक्षिणकोरियायाः गुमीनगरे एशियाई एथलेटिक्स चैम्पियनशिप इत्येतस्यां स्पर्धायां पुरुषवर्गस्य 10,000 मीटर मितस्य धावन प्रतियोगितायां स्वर्णपदकम् अधिगतः। गुलवीरेण 28 निमेषपरिमितस्य समयमालक्ष्य शीर्षस्थानम् अधिगतम्। इतः पूर्वं सेर्विन सेबेस्टियन इत्येषः अस्यां स्पर्धायां कांस्यपदकं विजितम् आसीत्। आईपीएल इत्येतस्यां 20-20 क्रिकेट क्रीडा स्पर्धा मालिकायाम् अद्य सायं लखनऊ नगरस्य एकाना क्रिकेट क्रीडाङ्गणे लखनऊ सुपर जायंट्स रॉयल चैलेंजर्स बेंगलुरु दलयोः मध्ये क्रीडा भविष्यति। क्रीडायाः आरम्भः सायं 7:30 भविष्यति। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य गांधीनगरे 5,500 कोटि रूप्यकाणाम् अनेकासां विकास परियोजनानाम् उद्घाटनम् आधारशिलास्थापनं च विहितवान्।
रक्षामन्त्रिणा राजनाथसिंहेन उन्नत मध्यम योद्धविमान AMCA इत्येतं कार्यक्रम निष्पादनाय स्वीकृतिः प्रदत्ता। अपि च भारतस्य गुलवीर सिंहेन दक्षिणकोरियायाः गुमिनगरे एशियाई एथलेटिक्स चैम्पियनशिप इत्येतस्यां स्पर्धायां स्वर्णपदकम् अधिगतः इति वार्ताः।